अस्तु सर्वेभ्यः नमस्कारः। आरम्भं कुर्मः वयम्। इतोपि सर्वे कुशलिनः? सर्वेषां स्वास्थ्यादिकं? सर्वेषामपि स्वागतम् अद्यतनकक्षायाम्। श्रीगणेशवन्दनां कृत्वा आरम्भं कुर्मः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। बहुवचनस्य अभ्यासं कृतवन्तः वयम्। इतोपि किं ह्यः अभ्यासं कृतवन्तः स्मरणे अस्ति कस्यापि? एकवचनं बहुवचनं च। इतोपि किं किम् उदाहरणं कोऽपि वदेत् जनद्वयम्? भगवान का वंतो हो जाता है और भौती का भौत्या हो जाता है जब अकार लगता है, लेकिन जब ईकार लगता है तो भौती जननी का भौत्या जनन्या हो जाता है। जनन्यः भवती जनन्यः भवती जननी भवत्यः जनन्यः एवम्। एक बार हम पश्यन्तु अत्र। इतोपि द्वितीय वचन में सर अहम भारतीय का वयम भारतीयः हो जाता है। अहम भारतीयः वयं भारतीयाः। शोभनम्। अस्तु समीचीनम्। नाम पुल्लिङ्गे एकवारं यः न आसीत् द्रष्टुं शक्नोति। पूर्वं यथा पश्यन्तु व्याघ्रः, एषः व्याघ्रः, एते व्याघ्राः एवं बहुवचने। सा माला, ताः मालाः, एषा द्रोणी, ताः द्रोण्यः, तथैव तत्तङ्गुलीयकं तानि अङ्गुलीयकानि। तदनन्तरं वयं पठितवन्तः यथा भवान् भारतीयः, भवन्तः भारतीयाः। पुल्लिङ्गे भवति भवान्, तदनन्तरं स्त्रीलिङ्गे भवति भवती, भवती भारतीया, भवती महिला, भवती सज्जना एवं प्रकारेण। तस्य बहुवचनं भवत्यः, भवती भवत्यः भारतीयाः। तदनन्तरं भवती जननी, भवत्यः जनन्यः, भवती भगिनी, भवत्यः भगिन्यः। अहं भारतीयः, वयं भारतीयाः। तर्हि नाम अग्रे एवं प्रकारेण कति इति अपि पठितवन्तः। इतः आरभ्य नाम पठनीयम् आसीत्। यथा पुस्तकं स्यूते अस्ति। पुस्तकं कुत्र अस्ति? पुस्तकं स्यूते अस्ति। चषकः हस्ते अस्ति। चषकः कुत्र अस्ति? हस्ते अस्ति। स्थालिका, चमसः स्थालिकायाम् अस्ति। चमसः कुत्र अस्ति? अस्ति। द्रोणी,
द्रोण्यां कूर्चः द्रोण्याम् अस्ति कूर्चः कुत्र अस्ति द्रोण्याम् अस्ति एवमेव नाम अग्रे वयम् अभ्यासार्थम् अत्र इतः एव आरम्भः करणीयः आसीत् मूलरूपेण न तर्हि अभ्यासं सप्तमी विभक्तौ परिवर्त्य वदामः आसन्दः आसन्दे आसन्दः आसन्दे हस्तः हस्ते च्यूतः स्यूते स्यूते ग्रन्थः ग्रन्थे देशः देशे दीपः दीपे दीपे पुस्तकं पुस्तके भवनं भवने फलकं फलके वाहनं वाहने नगरं नगरे वस्त्रं वस्त्रे माला मालायाम् अत्र मालेन भविष्यति मालायां स्त्रीलिङ्गे याम् इति भवति पुल्लिङ्गे ए इति योजयित्वा नाम कर्तुं शक्नुमः यथा स्यूतः स्यूते दीपः दीपे घटः घटे देशः देशे कक्षा चलति भो तद्नाम स्त्रीलिङ्गे याम् इति योजयित्वा परिवर्तनं भविष्यति यथा तत्र पश्यन्तु माला मालायां माला सभा सभायां गीता मीता शाखा पत्रिका संचिका उत्पीठिका लेखनी अत्र नाम परिवर्तनं किञ्चित् अस्ति न लेखनी लेखन्यां लेखनी कर्तरी घटी घट्यां कूपी अंकनी द्रोणी द्रोण्याम् इदानीं पश्यामः कथम् उदाहरणम् एतेषाम् उदाहरणानां कथं प्रयोगः भविष्यति यथा पश्यन्तु घटी घटी हस्ते अस्ति घटी कुत्र अस्ति इदानीं ज्ञातवन्तः एतेन यस्य परिवर्तनं करणीयं तन्मध्ये अस्ति लिखितं न यथा हस्तः अस्ति मृगः वनम् अस्ति मृगः कुत्र अस्ति वनं न महोदय परिवर्त्य वक्तव्यमस्ति वने वनं वने मृगः वने अस्ति फलं वृक्षः अस्ति फलं कुत्र अस्ति बालकः कुत्र अस्ति
बालकः गृहे अस्ति बालकः गृहे अस्ति। अर्चकः कुत्र अस्ति? अर्चकः मन्दिरे अस्ति अर्चकः मन्दिरे अस्ति। शोभनम्। पुस्तकं कुत्र अस्ति? पुस्तकं पुस्तकं ग्रन्थालये अस्ति। अग्रे पश्यामः। यथा पाठशाला पाठशालायाम्। छात्रः पाठशालायाम् अस्ति। छात्रः कुत्र अस्ति? पाठशालायाम् अस्ति वार्ता पत्रिका अस्ति। वार्ता कुत्र अस्ति? वार्तापत्रिकायाम् अस्ति वार्ता पत्रिकायाम् अस्ति। शोभनम्। उपनेत्रं कुत्र अस्ति? उपनेत्रं पेटिकायाम् अस्ति उपनेत्रं पेटिकायाम् अस्ति। शोभनम्। जलं कुत्र अस्ति? जलं जलं कुप्याम् अस्ति। जलं कुप्याम् अस्ति। मषी लेखनी अस्ति। मषी कुत्र अस्ति? मषीलेखन्याम् अस्ति शीलेखन्याम् अस्ति। अस्ति। असि नहीं, अस्ति। मशीलेखन्याम् अस्ति। गुरुजी मशी का क्या अर्थ है? मषी इत्युक्ते स्याही, इंक। ज्येष्ठः काशी अस्ति। ज्येष्ठः कुत्र अस्ति? ज्येष्ठः काश्याम् अस्ति शिक्षकः काशी अस्ति। शिक्षकः कुत्र अस्ति? विश्वनाथः वाराणसी अस्ति। विश्वनाथः कुत्र अस्ति? वाराणस्याम् अस्ति। महोदय ज्येष्ठ का अर्थ क्या है? ज्येष्ठ किं? ज्येष्ठ ज्येष्ठः इत्युक्ते अग्रजः। अग्रजं जानाति? बड़ा भाई। बड़ा भाई। हाँ, धन्यवाद। अस्तु, अग्रे चलामः। हाँ, चला। कस्य ध्वनिः आगच्छति? पुष्पं पुष्पाधानी अस्ति। पुष्पं कुत्र अस्ति? पुष्पं पुष्पधान्याम् अस्ति। पुष्पाधान्यां। पुष्पा पुष्पा इति चलचित्रं दृष्टवान् आसीत् वा न? पुष्प नास्ति, अत्र पुष्पा अस्ति। पुष्पाधान्याम् अस्ति। पुष्पं कुत्र अस्ति? पुष्पधान्याम् अस्ति शोभनम्, उत्तमम्। अब नाम इदानीं अहं पृच्छामि, नाम स्वीकृत्य सः वदेत्। अन्ये म्यूट् कुर्वन्तु सर्वेपि। कोऽपि एकः हस्तम् उत्थापयेत्। कोऽपि एकः जनः हस्तम् उत्थापयेत् उपरि। सञ्जीव महोदय, हस्तम् उपरि करोतु भवान्। पर्याप्तं पर्याप्तम्। इदानीम् अनन्या श्रीवास्तवा वदिष्यति। छात्रः कुत्र अस्ति? भवत्याः ध्वनिः न आगच्छति। अनन्या जी, भवती कथं वदति? अत्र ध्वनिरेव न आयाति। अस्तु, अंगद मौर्य जी। हाँ महोदय, नमो जी नमो नमः। छात्रः कुत्र अस्ति? छात्रा विद्यालय अस्ति। अन्यः इदानीम् आशीष शुक्ला महोदय। छात्रः कुत्र अस्ति?
छात्रः विद्यालये अस्ति। छात्रः विद्यालये अस्ति। शोभनम्। इदानीं समीचीनम् अभूत्। भाविनी महोदया, मीनः कुत्र अस्ति? मीनः नद्याम् अस्ति। शोभनम्। दीपक त्यागी महोदय, माता कुत्र अस्ति? माता गृहम्याम् अस्ति। गृहम्या कथं भवति महोदय? स्मरणे नास्ति? कथं परिवर्तनं भवति? देवबाबू महोदय, माता देवबाबू महोदय, गृहे अस्ति। गृहे, माता गृहे अस्ति। गृहं गृहे, भवनं भवने, वाहनं वाहने, एवं प्रकारेण तत्र रूपं चलति। यानं याने। पुनः वदतु, माता कुत्र अस्ति? माता गृहे अस्ति। पर्याप्तम्। देवबाबू महोदय, बालकः कुत्र अस्ति? देवबाबू जी, अस्तु, न वदिष्यति। धर्मेश महोदय, बालकः क्रीडाङ्गणाम् अस्ति। एतत् तु लिखितमेव अस्ति। क्रीडाङ्गणं तु लिखितमेव। भवान् किं कृतवान्? क्रीडाङ्गणायाम् अस्ति। क्रीडाङ्गणायां भविष्यति। दिलवर महोदय, क्रीडाङ्गणे अस्ति। बालकः क्रीडाङ्गणे अस्ति। वाह, भवान् तु इतोपि अधिकः। जीवनलाल पटेल महोदय, जी सर। बालकः कुत्र अस्ति? बालकः गृहे अस्ति। गृहे कथम् अत्र भविष्यति? अत्र बालकः क्रीडाङ्गणम् अस्ति। भवान् भिन्नं वाक्यं वदति। कौशिक खांडेकर महोदय, कौशिक महोदय, अस्तु अस्तु, भवतु, भवान् म्यूट् एव भवतु। बहिः अस्ति। कुन्दन मिश्र महोदय, आं महोदय, बालकः क्रीडाङ्गण्याम् अस्ति। वाह, उत्तमम्। परमानंद शर्मा महोदय, महोदय, परमानंद महोदय, बालकः क्रीडाङ्गण्याम् अस्ति। प्रवीण महोदय, बालकः क्रीडाङ्गणे अस्ति। बालकः क्रीडाङ्गणे अस्ति। क्रीडाङ्गणं क्रीडाङ्गणे, भवनं भवने, वाहनं वाहने, एवं प्रकारेण परिवर्तनं भवति। गृहं गृहे। अत्र क्रीडाङ्गणायां कथं भविष्यति? यत्र आकारान्ते स्त्रीलिङ्गैक, इत्युक्ते नाम स्त्रीलिङ्गे एव याम् इति भवति, पुल्लिङ्गेन अथवा नपुंसकलिङ्गेन। भवतु, अग्रे चलामि तर्हि। मसी लेखनी अस्ति। प्रीति महोदया, मशी लेखन्या अस्ति। मसी लेखन्य अस्ति। राकेश शर्मा महोदय, गलत हो गया। नहीं, मशी अस्ति। किम? मशी लेखन्याम् अस्ति। मशी लेखन्याम् अस्ति। लेखनी लेखन्यां, नदी जी, नद्यां, घटी घट्यां, शोधनी शोधन्यां, अंकनी अंकन्यां, जलकूपी जलकूप्यां। मशी का मीनिंग क्या हो गया? मसी स्याही, इंक। हाँ, संजीव मिश्रा महोदय, अर्चकः मन्दिरम् अस्ति। अर्चकः कुत्र अस्ति? अर्चकः मन्दिरे अस्ति।
अर्चकः मंदिरे अस्ति शोभनम्। श्रीकांत महोदय, पुष्पं वाटिका अस्ति। पुष्पं वाटिकायाम् अस्ति। पुष्पं वाटिकायाम् अस्ति। अस्तु, इदानीम् अन्यः अपि कोऽपि वदिष्यति अथवा अहमेव वदामि? अत्र पश्यन्तु, माता गृहम्। माता कुत्र अस्ति? माता गृहे माता गृहे अस्ति। माता गृहे। गृहे अस्ति। पुष्पं लता। पुष्पं कुत्र अस्ति? सुधा नाम सुषमा चौधरी महोदय। सुषमा चौधरी महोदय। पुष्पं वाटिकायाम् अस्ति। पुष्पं वाटिकायाम् अस्ति शोभनम्। इदानीं वदिष्यति यस् तिवारी महोदय। अत्र लता आसीत् खलु, वाटिका किमर्थं वदति? अत्र आसीत् लता, पुष्पं लता अस्ति। पुष्पं तर्हि किं भविष्यति? पुष्पं लतायाम् अस्ति। यद् दृश्यते तदेव इदानीम्। अनन्तरं यदा अहं वदामि तदा नवीनं वाक्यं वदन्तु। यस् तिवारी महोदय। सुषमा महोदय म्यूट् करोतु। यः वदति साक्षात् म्यूट् भवेत्। मम बारं एवं न कथनस्य आवश्यकता भवेत्। ज्ञानं पुस्तकम् अस्ति। ज्ञानं पुस्तकम् अस्ति। परिवर्त्य वदतु, ज्ञानं कुत्र अस्ति? ज्ञानं पुस्तकाया अस्ति। ओ वाह, यः इत्युक्ते नाम ध्यानेन न पश्यति। अहं ह्यः अपि एतावत् अभ्यासं कारितवान् आसम्। अरविन्द महोदय। ज्ञानं पुस्तके अस्ति। ज्ञानं पुस्तके अस्ति। पुस्तकं पुस्तके कतिवारम् अहं बोधयामि भो? एकवारं पश्यन्तु पुनः भवन्तः। यथा चित्रे पश्यन्तु। हरि ओम्, कस्य ध्वनिः आगच्छति? रिमूव भी कर देंगे तभी सब सुधरेंगे। चित्रं पुस्तकम् अस्ति। चित्रं पुस्तके अस्ति। चित्रं कुत्र अस्ति? चित्रं पुस्तके अस्ति। पुस्तके अस्ति। तथैव नाम अत्र पश्यन्तु। पुस्तकं पुस्तके। माता भवनम् अस्ति। माता कुत्र अस्ति? माता भवने अस्ति। माता भवने अस्ति। फलकं। फलकं नाम प्रकोष्ठ शब्दाः अथवा वाक्यानि फलकं फलकानि सन्ति। फलकानि अत्र भविष्यति। वाक्यानि सन्ति खलु? अच्छा, फलके वाक्यानि फलकम् अस्ति सन्ति। वाक्यानि फलकं सन्ति। किं भविष्यति? वाक्यानि फलके। वाक्यानि फलके सन्ति। फलकं श्वेतफलकं, कृष्णफलकं, हरितफलकं यद् भवति तस्मिन् किमपि वाक्यं लिखितवान् तर्हि वाक्यं फलके अस्ति अथवा वाक्यानि फलके सन्ति। इसका मीनिंग क्या हुआ इस लाइन का? वाक्यानि फलके सन्ति। वाक्यानि बहुत से वाक्य फलके, फलक में अर्थात बोर्ड में ना? फलक मीन्स बोर्ड में। हाँ, बोर्ड। कृष्ण फलकम अस्ति चेत् ब्लैक बोर्ड।
ग्रीन् बोर्ड् अस्ति चेत् हरितफलकं, श्वेतफलकम् अस्ति चेत् नाम वैट् बोर्ड्। बोर्ड् अपि भवति, द्वितीयं नाम यत् बैनर् भवति तस्य कृतेपि उपयोगः फलकस्य भवति, फलकं न। यदि श्वेतफलकं, कृष्णफलकं, हरितफलकम् एवं किमपि अस्ति चेत् नाम बोर्ड्, नास्ति चेत् टेक्स् इति बैनर्, जानन्तु न। जी गुरुजी। अस्तु, वाहनं, वाहनम् इत्यस्य किं भविष्यति? वाहनं वाहने। वाहने। तैलं वाहनम् अस्ति, तैलं कुत्र अस्ति? तैलं वाहने अस्ति। नगरं, नगरं जना नगरे अस्ति। जनाः नगरे अस्ति अथवा जनाः नगरे सन्ति। जनाः कुत्र सन्ति? जनाः नगरे सन्ति। जनाः नगरे सन्ति। वस्त्रं, वस्त्रे वस्त्रं वस्त्रे नाम शरीर तत्तु न, अत्र पश्यन्तु पूर्वं तत्र नाम कपाट, गृहम् अथवा मलिनता, मलिनता वस्त्रम् अस्ति। मलिनता कुत्र अस्ति? वस्त्रे वस्त्रे अस्ति। अच्छा जी, अलमारी को क्या कहेंगे? अलमारी, अलमारी, अलमारी इत्यस्य कृते नाम कपाटिका। कपाटिका वस्त्रे अस्ति। वस्त्रे कपाटिका अस्ति। वस्त्रं, वस्त्रं भवति खलु, वस्त्रं कपाटिका, कपाटिकायां, वस्त्रं कपाटिकायाम् अस्ति अथवा वस्त्रं शरीरे अस्ति। शरीरे अपि तु धारयन्ति खलु। तिलकं ललाटे अस्ति, केशाः शिरसि सन्ति। पाटकायां वस्त्रे अस्ति सन्ति। यथा नाम माला कण्ठे अस्ति, रक्षासूत्रं हस्ते अस्ति। इतोपि पश्यन्तु किं किं प्रकोष्ठे, भवतां प्रकोष्ठे किम् अस्ति? यथा अङ्कनी, लेखनी हस्ते अस्ति। शोभनम्। एकमेकं वाक्यं सर्वेपि वदन्तु। जले कूप्याम् अस्ति। जलं, जलं कूप्याम् अस्ति। सुधांशु महोदय। जी। वदतु वाक्यमेकम्। प्रीति महोदय, भवती वदतु। उपनेत्रं नेत्रे अस्ति। नेत्रे अस्ति। गुरुजी। कः पृच्छति? हाँ, वदतु। पादुका चरणे अस्ति। किं? पादुका, पादरक्षा कुत्र अस्ति? पादरक्षा चरणे अस्ति। पादरक्षा चरणे किं? चरणयोः। एकस्मिन् पादे न भवति खलु। एक पैर में तो चप्पल पहन के चलते नहीं है। ग्रंथे पुस्तकालयाम् अस्ति। किं?
पुनः वदतु महोदय। आचार्य जी, हाँ, ग्रन्थे पुस्तकाल्याम् अस्ति। ग्रन्थः ग्रन्थाः ग्रन्थः पुस्तकालये अस्ति, ग्रन्थाः पुस्तकालये सन्ति। भाविनी महोदया, भवती वदतु। औषधि चमसे अस्ति। औषधि कुत्र अस्ति? चमसे। चमसे अस्ति। शोभनम्। आम्, पूर्वं चमसे एव औषधि भवति स्म। रॉकी महोदय। अहं देशे वरद अस्ति। पुनः वदतु। अहं देशे वरद अस्ति। अहं देशे, मम देशः भारतम् अस्ति, तत्तु भिन्नं वाक्यं। यथा अहं भारते वसामि, भारतं भारते, अहं भारते अथवा भारतदेशे वसामि। वदतु वाक्यं पूर्णं। भवान् कुत्र वसति? मम भारतदेशे वसन्ति। मम भारतदेशे न वसन्ति। मम भारतदेशे यत्किमपि प्रसिद्धम् अथवा तदस्ति, नाम अहं भारतदेशे वसामि अथवा वयं भारतदेशे वसामः। वयं भारतदेशे वसामः। इदानीं धर्मेश महोदय। अग्निचुल्ली अनिलकोशायाम् अस्ति। अग्निचुल्लिः अनिलकोशे अथवा अग्निचुल्ली अनिलकोशे किमर्थं भविष्यति? अग्निचुल्लिः नाम पाकशाला, पाकशालायाम् अग्निचुल्लिः पाकशालायाम् अस्ति अथवा अनिलचुल्लिः पाकशालायाम् अस्ति। अग्निचुल्ली किमर्थं महोदय? अग्निचुल्ली अथवा मूलरूपेण तस्य नाम अस्ति अनिलचुल्लिः। न गैस् भवति खलु? आम् महोदय। हाँ, येन भोजननिर्माणं भवति तदेव भवति अनिलचुल्लिः। हाँ, अनन्या महोदय, भवती एकं वाक्यं वदतु। प्रकाशालय, इसका मतलब पाकशाला। पाकशाला, प्रकाशालयः न, पाकशाला यत्र भोजननिर्माणं भवति। ओके, भोजनशाला, किचन। देवबाबू महोदय, यः उक्तवान् सः नाम म्यूट् भवेत्, अन्यथा अहं बहिः करिष्यामि, बारं बोधनं न करिष्यामि। तस्य ध्वनिः आगच्छति। दीपक महोदय। महोदय, कूप्यां जले अस्ति। जलं कूप्याम् अस्ति। कूप्यां कथं? आम् महोदय। न, आम्। जले कूपी भवितुं शक्नोति, एवं नास्ति। यथा कूपी जले अस्ति, तत्र भवति खलु, कुत्रापि तदपि स्थापयितुं शक्नुमः। नाम किन्तु मूलरूपेण यद् वाक्यं भविष्यति, यत् जलं कूप्याम् अस्ति, न पातुं यत् जलं भवति तत्तु कूप्याम् अस्ति। किन्तु नद्याम् अथवा अन्यत्र सर्वत्रापि जले एव बहवः जनाः कूपीं क्षिपन्ति। तर्हि तत्र भवति नदी नद्यां, यथा कूपी नद्याम् अस्ति अथवा कूपी जले अस्ति, एवमपि भवितुं शक्नोति। धर्मेश महोदय। गद्य पुस्तके अस्ति। गज्जलम, पुस्तके अस्ति। कौशिक महोदय।
ध्वनिः नागच्छति, किमपि वक्तुम् इच्छति, न इच्छति चेत् हस्तं न उत्थापयन्तु। भवता ध्वनिः सम्यक् नागच्छति। रॉकी शर्मा महोदय, भवान् वदतु। स्यूते अस्ति। किम्? स्यूते अस्ति। अस्तु, भवतु। यथा धनकोशः कोशे अस्ति। जी अस्य ध्वनिः आगच्छति वारं वारं नाम अस्ति। दीपक महोदय, भवान् म्यूट् न भवति, वारं वारम् अनावश्यका ध्वनिः आगच्छति भवतः। कतिवारम् अहं बोधयामि? भवतः कारणात् अन्येपि नाम समस्याग्रस्ताः भवन्ति, अहमपि। यत्र वसन्तु यत्र अनावश्यकध्वनिः नागच्छेत्, तथा च यदा वक्तुमिच्छन्ति तदा एव वदन्तु, अन्यथा म्यूट् कृत्वा एव भवन्तु। चलन्तु तर्हि एतस्य अभ्यासं भवन्तः कुर्वन्तु। अहं PDF प्रेषितवान् अस्मि समूहे न। अनन्तरं नाम यदि नपुंसकलिङ्गे भवति तथापि पुल्लिङ्गवदेव अत्र परिवर्तनं भवति। यथा विद्यालयः विद्यालये, गृहं गृहे, क्रीडाङ्गणं क्रीडाङ्गणे, वाहनं वाहने, यानं याने, एवं प्रकारेण मन्दिरं मन्दिरे। तर्हि इतः एव चलनीयमासीत्। ज्ञानं पुस्तकम् अस्ति। इदानीं वदिष्यति जीवनलाल महोदय। म्यूट् अस्ति भवान्। अस्तु, अग्रे वदामि अहं। प्रीति महोदय वदेत्। ज्ञानं कुत्र अस्ति? ज्ञानं पुस्तके अस्ति। यश महोदय। फलं वृक्षः अस्ति। फलं कुत्र अस्ति? फलं वृक्षे अस्ति। फलं वृक्षे अस्ति। छात्रः विद्यालयः। सुधांशु महोदय। परमानंद महोदय। छात्रः विद्यालयाम् अस्ति। किं? विद्यालयाम् अस्ति। वाह, इत्युक्ते भवन्तः नाम ध्यानेन न शृण्वन्ति। पठिष्यन्ति चेत् एतावत् बोधयामि, अस्य लाभः नास्ति। कुत्रापि लिखन्तु अपि कथं परिवर्तनं भवति। छात्रः विद्यालये अस्ति। विद्यालयः विद्यालये, पुल्लिङ्गे कथं भवति? विद्यालयः विद्यालये, घटः घटे, चमसः चमसे, छात्रः छात्रे, एवं प्रकारेण हस्तः हस्ते। तत् सर्वमपि सम्यक् प्रकारेण भवन्तः पश्यन्तु। छात्रः विद्यालये अस्ति। प्रवीण महोदय। चालकः यानम् अस्ति। प्रवीण महोदय। संजीव महोदय। चालकः याने अस्ति। चालकः याने अस्ति। वैद्यः आसन्दः अस्ति। संजीव महोदय। वैद्यः आसन्दे अस्ति। वैद्यः आसन्दे अस्ति। चित्रं पाठः अस्ति। चित्रं कुत्र अस्ति? चित्रं पाठे अस्ति। चलन्तु भवन्तः। अस्तु। अबिदानीं पश्यन्तु अग्रे। एतस्य सम्यक् प्रकारेण ज्ञानं जातम्। अबिदानीं चित्रं दृष्ट्वा वाक्यनिर्माणं करणीयमस्ति न? कः वदिष्यति? हस्तम् उत्थापयेत्।
हाँ धर्मेश महोदय। फलं वृक्षे अस्ति। फलं वृक्षे अस्ति शोभनम्। अन्यः कः वदति? एक निमेष। पूजा सियोल महोदय। फलं वृक्षे सन्ति। फलं वृक्षे सन्ति कथं भविष्यति? फलानि वृक्षे। फलानि महोदय क्षम्यतां, फलानि वृक्षे सन्ति। श्रीकांत बोरकर महोदय। इतोपि नाम फलं तु अस्ति, इतोपि किञ्चित् स्पष्टता पूर्वकं वक्तुं कः इच्छति? श्रीकांत महोदय। वृक्षे वनम् अस्ति। वृक्षे वनमस्ति। अत्र चित्रं दृष्ट्वा वदतु। अत्र पश्यतु, पनसम् अथवा पनसफलं, पनसफलं, पनसानि, पनसं, पनसानि, वृक्षः अस्ति। न तर्हि पनसानि कुत्र सन्ति? पनसानि वृक्षे अस्ति। अस्ति अहं कुत्र उक्तवान्? सन्ति। कुत्र सन्ति इति उक्तवान् खलु? सन्ति। पनसानि कुत्र सन्ति? पनसानि वृक्षे सन्ति। पनसानि वृक्षे सन्ति शोभनम्। इदानीं वदिष्यति। अग्रे मे चलामः। कुन्दन महोदय। महोदय। वाक्यं बालकः लेखनी अस्ति। अच्छा, बालकः लेखनी अस्ति। गलत हो गया महोदय। आशीष शुक्ला महोदय। अत्र लेखनी हस्ते अस्ति। हाँ, अत्र पश्यन्तु किम् अस्ति? हस्तः दृश्यते, लेखनी, हस्तः लेखनी। अब इदानीं पश्यन्तु किं कुत्र अस्ति न? लेखनी हस्ते अस्ति न? कुक्कुरम् उत्पीठिकायाम् अस्ति। कुक्कुरः अथवा शुनकः। कुक्कुरः उत्पीठिकायाम् अस्ति। कुक्कुरः उत्पीठिकायाम् अस्ति अथवा कटः, तल्पः। तल्पः अपि वक्तुं शक्नोति। भाविनी दुबे महोदय। नक्षत्रम् आकाशः अथवा नक्षत्राणि, नक्षत्राणि आकाशः। नक्षत्राणि आकाशे सन्ति। नक्षत्राणि आकाशे सन्ति अथवा आकाशः नक्षत्राणि सन्ति, किं भविष्यति? नक्षत्र आकाश में है तो नक्षत्राणि आकाशे सन्ति। एवं अहं केवलं परीक्षणाय वदामि। भवन्तः किं समीचीनमस्ति तद् वदन्तु न। यथा कुन्दन महोदयः पूर्वम् उक्तवान्, हस्तः लेखन्याम् अस्ति न, तथैव तदर्थमेव अहम् इदानीं वदिष्यति दीपक महोदय। वदतु। जलम् अथवा नदी, मीनः। मीनः जलम् अस्ति। मीनः जलम् अस्ति। जले अस्ति। भवतां सर्वेषां ध्यानं कुत्र भवति इति अहं बहु चिन्तितः। पुनः वदतु वाक्यं। मीनः नद्याम् मीनः नद्याम् अस्ति। यदि बहुवचने वदति चेत् मीनाः, मीनाः नद्यां सन्ति। मीनाः कुत्र सन्ति? मीनाः कुत्र सन्ति? मीनाः नद्यां सन्ति। इदानीं धर्मेश महोदय वदेत्। मीनाः तडागे सन्ति। हाँ, तडागे अपि सन्ति। मीनाः तडागे सन्ति। हाँ, दिलवर महोदय, द्वितीयं चित्रं दृष्ट्वा वानरः अथवा शाखा वानरः। शाखा वानरे अस्ति। एतदर्थमेव अहं परिवर्त्य किञ्चित् उक्तवान् आसम्।
जीवनलाल वानरः महोदय, शाखा अस्ति। जीवनलाल महोदय, जी वाक्यम शाखा वानरः। अस्तु रॉकी, शाखा बाणरः अस्ति। राकी महोदय वदिष्यति। रॉकी, वानर शाखे अस्ति। न शाखा। शाख्याम् अस्ति। दीपक त्यागी महोदय, वानरः शाखे अस्ति। अच्छा। आशीष शुक्ला महोदय, वानरः शाख्याम् अस्ति। भाविनी दुबे महोदय, वानरः शाखायां तिष्ठति। यावत् वाक्यं सिद्धं न भविष्यति तावदहम् उच्चारणं कारयिष्यामि। इदानीं किञ्चित् समीचीनम्। हाँ, दीपक महोदय, साक्षात् उक्त्वा भवान् म्यूट् न करोति। अनावश्यक ध्वनिः आगच्छति, खर् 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 खर्। यद् अहं किमपि वदामि चेत् तदा अवरोधः भवति। क्षमा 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 हाँ, किन्तु तथा अग्रे न भवेत् इति क्षमा याचने समस्या नास्ति, किन्तु वारं वारं भवान् तथैव करोति, एवं न करोतु। अत्र पश्यन्तु, वानरः शाखा। अहं किम् उक्तवान्? पूर्वं शाखा उक्तवान्। भवन्तः कुत्र अस्ति कः तत् पश्यन्तु। शाखायाः उपरि वानरः अस्ति, यतः वानरः शाखा शाखायाम्। अत्र शाखे कथं भविष्यति? शाखा नास्ति, शाखा। एतावत् अहं शुद्धम् उच्चारणं कुर्वन् अस्मि, तथापि नाम भवन्तः तथा कुर्वन्ति। शाखा शाखायाम्, लता लतायाम्। अत्र याम् योजनीयमस्ति। स्त्रीलिङ्गे आकारान्त स्त्रीलिङ्गे याम्, अथवा ईकारान्त इत्युक्ते स्त्रीलिङ्गे याम् इति योजनं भवति। गीता गीतायाम्, न कूपी कूप्याम् भवतु। अग्रे पश्यामः। अग्रिमं वाक्यं कः वदिष्यति? हस्तमुत्थापयेत्। अग्रिमं वाक्यम् अद्य पुस्तकालयम् अस्ति। अद्य पुस्तकालयम् अस्ति। ह्यः नासीत् वा? भाविनी दुबे महोदय, पुस्तकं चलतु अहं वदामि वाक्यं। पुस्तकालयः, पुस्तकानि अथवा पुस्तकं, यत्किमपि वदन्तु। पुस्तकानि वदिष्यन्ति चेत् नाम बहुवचने पुस्तकानि, यतोहि पुस्तक एकं पुस्तकं नास्ति, अतः पुस्तकानि। पुस्तकालयः पुस्तकालयः पुस्तकानि। वदतु परिवर्त्य। पुस्तकानि पुस्तकालये अस्ति। अस्ति न, सन्ति। बहुवचने सन्ति। पुस्तकानि पुस्तकालये सन्ति। पुस्तकानि कुत्र सन्ति? पुस्तकानि पुस्तकालये सन्ति। इदानीम् अग्रे पश्यन्तु। मार्गः, वाहनम्। कः वदिष्यति? हस्तमुत्थापयेत्। पूजा सियोल महोदय, मार्गे यानम् अस्ति। मार्गे यानम् अस्ति। शोभनम्। आवश्यकं नास्ति यत् पूर्वं यानमेव भवेत्, न, कुत्रापि कर्तुं शक्नुवन्ति। अस्तु, पूजा सियोल महोदय, भवती उक्तवती? हाँ, भवती तु उक्तवती एव। द्वितीयं वाक्यं वदिष्यति प्रीति महोदय। आं गुरुजी। अत्र पश्यतु, मूर्तिः, कपाटिका। कपाटिका न, अत्र पात्रम् इति वदन्तु। मूर्तिः पात्रम्। मूर्तिः पात्रे अस्ति। मूर्तिः पात्रे अस्ति। पादरक्षा बिडालः। अग्रिमे कः वदिष्यति? हस्तमुत्थापयेत्। भाविनी महोदय वदतु।
बिडालः पादरक्षे अस्ति। अन्यः कः वक्तुम् इच्छति? अनन्या जी भवती न शृणोति वा? धर्मेश महोदय। बिडालः पादरक्षे अस्ति। ओ एक बार हम पुनः शृण्वन्तु। बिडालः पादरक्षा। संजीव महोदय। गुरुदेव, वाक्यं बिडालः पादरक्षा अस्ति। बिडालः पादरक्षायाम् अस्ति। इदानीं समीचीनं। पादरक्षे न, पादरक्षे कथं? पादरक्षा। अहम् एतावत् शुद्धम् उच्चारणं कुर्वन्नस्मि। एतत् लिखन्तु, नाम पुल्लिङ्गस्य यथा विद्यालयः विद्यालये, तदा एव स्मरणे आगमिष्यति। PDF पठनेन किमपि न भविष्यति। लेखनी टिप्पणी पुस्तिका च हस्ते भवेत्। लेखनी हस्ते अस्ति, टिप्पणी पुस्तिका उत्पीठिकायाम् अस्ति। तदनन्तरं पठन्तु। केवलम् अत्र कथाश्रवणेन लाभः नास्ति, न भविष्यति। कथां श्रोष्यन्ति, यथा कथां तत्र श्रोतारः गच्छन्ति, श्रुत्वा आगच्छन्ति, तदनन्तरं तस्य श्रवणं मननं निधिध्यासनं न कुर्वन्ति, तन्न भवति, तस्य लाभः नास्ति। तथैव अत्रापि अस्ति। लेखनमपि कुर्वन्तु किञ्चित्। स्वस्य भवति लेखनं, सः दीर्घं कालं यावत् तिष्ठति, स्मरणे भवति। अस्तु, तर्हि अग्रे चलामः। एतत्तु अहं बिडालः पादरक्षा पादरक्षायां बिडालः पादरक्षायाम् अस्ति। पादरक्षायां स्त्रीलिंग मध्ये अस्ति। पादरक्षा। पूर्वमेव अहम् उक्तवान् आसम्, जिसमें आ या बड़ी ई, दीर्घ आकार और दीर्घ ईकार होगा, वहां पर वो स्त्रीलिंग का होगा स्पष्ट रूप से। प्रायः कुछ उदाहरण जो उनके अपवाद थे वो भी बताया था, जैसे माता, पिता, दाता, रिकारांत शब्द, या फिर कुछ अन्य उदाहरण हैं, जैसे दारा हो गया। दारा पुल्लिंग का शब्द है तो आकारांत, किंतु ये पुल्लिंग का शब्द माना जाता है। तो कुछ अपवाद को छोड़ करके बाकी आपके सब वो मिल जाएंगे, तो सोचना ही नहीं है, और आरंभ में आपको कठिन दिया नहीं जाएगा। भवतु नाम। अत्र पश्यन्तु, अद्य मंगलवासरः, केवलं चिन्तनं कुर्वन्तु। श्वः बुधवासरः, परश्वः गुरुवासरः, प्रपरश्वः शुक्रवासरः, अथवा अद्य अस्ति शुक्रवासरः न, अद्य शुक्रवासरः, श्वः शनिवासरः, परश्वः रविवासरः, प्रपरश्वः सोमवासरः। एतस्य अनुसारं पुनः चलामः। अद्य मंगलवासरः, ह्यः सोमवासरः, पर्ह्यः रविवासरः, प्रपर्ह्यः शनिवासरः। तर्हि नाम अद्य मंगलवासरः, ह्यः सोमवासरः, पर्ह्यः रविवासरः, प्रापर्ह्यः शनिवासरः। पुनश्च इदानीं अद्य शुक्रवासरः अस्ति, अतः तथानुगुणं वदामः। अद्य शुक्रवासरः, श्वः शनिवासरः, परश्वः कः वासरः? प्रापरश्वः सोमवासरः। अद्य शुक्रवासरः। ह्यः गुरुवासरः। पर्ह्यः बुधवासरः। प्रापर्ह्यः
मङ्गलवासरः मङ्गलवासरः। अस्तु, इदानीं कः वक्तुं शक्नोति एवं प्रकारेण हस्तम् उत्थापयेत्? कस्य अवगमनम् अभवत्? पूजा सियोल महोदय, भवती चिन्तयतु अद्य अस्ति नाम अद्य रविवासरः। अद्य रविवासरः, श्वः सोमवासरः, परश्वः मङ्गलवासरः, प्रपरश्वः बुधवासरः, अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, परपर्ह्यः वासरः, प्रापर्ह्यः गुरुवासरः। शोभनम्, उत्तमम्। अन्यः कः वक्तुमिच्छति? अस्तु, सञ्जीव महोदय। अद्य रविवासरः, श्वः सोमवासरः, परश्वः सोमवासरः, प्रपरश्वः बुधवासरः, परप्रपरश्वः गुरुवासरः। अत्र यावत् अस्ति महोदय, अधिकं ज्ञानं न दर्शयतु। भवन्तः ज्ञानिनः विद्वांसः सन्ति, अहं जानामि, किन्तु तत्र यावदस्ति तावदेव पठन्तु। इतोपि ज्ञानम् अनन्तरं न भवतः कृते समस्या भवेत्, न अन्येभ्यः। भाविनी दुबे महोदय। अद्य रविवासरः, श्वः सोमवासरः, परश्वः मङ्गलवासरः, प्रपरश्वः बुधवासरः। अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, प्रपर्ह्यः गुरुवासरः। अस्तु, इतोपि कः वदिष्यति? दीपक महोदय। वदतु। अद्य अस्ति अद्य बुधवासरः। अद्य बुधवासरः, श्वः गुरुवासरः, परश्वः गुरुवासरः, परश्वः शुक्रवासरः, परश्वः शनिवासरः, ह्यः मङ्गलवासरः, परह्यः सोमवासरः, प्रपरह्यः प्रपरह्यः रविवासरः। सरयः न वासरः, वासरः। उच्चारणं समीचीनं भवेत्, तदर्थमेव अहं वदामि। सम्यक् उच्चारणं करिष्यन्ति चेत् समीचीनम्, अन्यथा नाम अस्तु। इदानीम् अहं वदामि। प्रीति महोदय। गुरुजी। अद्य चिन्तयतु, अद्य सोमवासरः। अद्य सोमवासरः, श्वः मङ्गलवासरः, परश्वः बुधवासरः, प्रपरश्वः गुरुवासरः। ह्यः रविवासरः, परह्यः शनिवासरः, प्रपर्ह्यः शुक्रवासरः वासरः। प्रपर्ह्यः शुक्रवासरः। अस्तु, शोभनम्, उत्तमम्। नाम इदानीम् एतावदेव। श्वः पुनः समयेन वयम् आगच्छामः, तर्हि अग्रे कक्षा भविष्यति न? इदानीं सर्वेपि म्यूट् भवन्तु। म्यूट् कृत्वा एव शान्तिमन्त्रम् उक्त्वा विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः, पुनर्मिलामः। नमो नमः महोदय। नमो नमः। नमो नमः।
नमो नमः। अन्यस्य कस्यापि कोऽपि प्रश्नः? नमो नमः। जी नमो नमः। गुरुदेव अभी जो लास्ट वाला पेज दिखाए थे उसमें उसका अर्थ बताइए ना सर। इसका उदय शव और परशुव का। अच्छा, अभी अर्थ आपको नहीं समझ में आया है? नहीं सर, पूरा अर्थ नहीं समझ में आया। जैसे क्या है, अद्य मतलब आज, श्वः कल, परश्वः परसों, आने वाले के लिए है ना, प्रापरश्वः उसके बाद का कल ना, नरसों। अद्य आज, ह्यः कल बीता हुआ, परह्यः दिन के हिसाब से भी तो आप देख सकते हैं। यथा पश्यतु अद्य शुक्रवासरः, ह्यः गुरुवासरः, परह्यः बुधवासरः, प्रापर्ह्यः मंगलवासरः। अद्य शुक्रवासरः, श्वः शनिवासरः, परश्वः रविवासरः, प्रापरश्वः नाम सोमवासरः। इदानीं ज्ञानम् अभवत् वा न? धन्यवाद गुरुजी। इतोपि हाँ, राकी महोदय, कः प्रश्नः भवतः? आचार्य जी, जी मैं हूँ जम्मू से बेसिकली, तो थोड़ा ना हिंदी मैं चाहता हूँ कि थोड़ा थोड़ा आप हिंदी में बता दिया करें बीच में। मुझे संस्कृत प्रॉपर समझ नहीं आ रहा। अब बीच बीच का मतलब है कि जहां आपको ना समझ में आप बाद में पूछ सकते हैं। मूल रूप से भाषा कोई भी हो तो वो उसी भाषा में पढ़ाई। अगर आपको अंग्रेजी हिंदी में पढ़ाएंगे, आप कहाँ से हैं मूलतः? मैं जम्मू से, मतलब जम्मू कश्मीर में, जम्मू अखनूर। अच्छा, तो अब जम्मू मान लीजिए, वहाँ की जम्मू की जो भी भाषा हो ना, अब उस भाषा में अगर आपको अंग्रेजी सिखाई जाएगी तो आप अंग्रेजी नहीं सीख सकते हैं। नहीं नहीं, वो तो ठीक है। हाँ, मतलब मेरा आपको कहने का वो नहीं मतलब समझ में आ रहा है, आप वो बाद में, जैसे अभी पूछ रहे हैं महोदय कि क्या होगा, उस प्रकार से, या फिर बीच में भी समय जैसा रहेगा उस हिसाब से बताया जा सकता है। जहां आपको नहीं समझ में आप पूछ लीजिए। जी ठीक। अन्यस्य कस्यापि कोऽपि प्रश्नः नास्ति? जी गुरुदेव। तर्हि वयं विरमामः न? सर्वेभ्यः नमो नमः। नमो नमः।